ओम नमो वेंकटेशाय। अयि संस्कृत मित्राणि, अस्माकं संस्कृत प्रपंचे शास्त्रीय संप्रदाय अपि भवन्ति, धार्मिक संप्रदाय अपि भवन्ति। धार्मिक संप्रदायेषु यदि वयं पश्यामः चेत् शैव संप्रदाय, वैष्णव संप्रदाय, रामानुज संप्रदाय इत्यादयः सन्ति। संस्कृत साहित्य प्रपंचे यदि पश्यामः चेत् षट् संप्रदायाः भवन्ति। रस संप्रदाय, अलंकार संप्रदाय, रीति संप्रदाय, ध्वनि संप्रदाय, वक्रोक्ति संप्रदाय, औचित्य संप्रदाय इत्यादयः षट् संप्रदायाः भवन्ति। उभयोरपि संप्रदायोः नाम धार्मिक संप्रदाय, शास्त्रीय संप्रदायश्च लक्ष्यं किमस्ति? नाम धार्मिक संप्रदायानां लक्ष्यमस्ति धर्मस्य रक्षा। येन केन प्रकारेण अपि धर्मस्य रक्षा कुर्वन्ति। शास्त्रीय संप्रदायस्य रक्षा तद् कर्तव्यं किं भवति? नाम संस्कृत साहित्यस्य वर्धनं, संवर्धनं, रक्षा तदपि रक्षणं कार्यं कुर्वन्ति। तर्हि शास्त्रीय संप्रदाय यद् भवति तस्य संप्रदायस्य अनेके आचार्याः सन्ति। नाम शोभाजनकानि तत्त्वानि सन्ति। तत्र रस, पाक, शय्या, वृत्ति, रस, अलंकार इत्यादि रीति इत्यादयः सन्ति। तेषु षट् संप्रदायाः भवन्ति। नाम भरतमुनि संप्रदायः कस्य प्रवर्तकः अस्ति? भरतमुनि नाट्यशास्त्रस्य अस्ति। नाट्यशास्त्रस्य प्रवर्तकः भरतमुनि वदति नाम काव्यस्य शोभाजनके केवलं रस एव प्रधानं भवति। द्वितीयम् अलंकारशास्त्रस्य प्रवर्तकः भवति भामः। चेत् भामः किं वदति? काव्यस्य शोभां तु रस एव वर्धन्ति, विना रसेन तु काव्यं किमपि अस्ति एव न। रीति संप्रदाये वामनः वदति रीति तु काव्यस्य आत्मा एव अस्ति रीति। पुनः वक्रोक्ति संप्रदाये आनंदवर्धनः। ध्वनि संप्रदाये किं भवति? नाम यस्मिन् काव्ये ध्वनि नाम्ना किमपि अस्ति एव न, ध्वनि एव नास्ति चेत् तत् काव्यमेव नास्ति। यस्मिन् काव्ये ध्वनि अस्ति चेत् सः काव्यः उच्चतरः, उत्कृष्टः, प्रथमकाव्यश्च वर्तते। यस्मिन् न्यूना अस्ति सः मध्यमः, यस्मिन् अस्ति एव न ध्वनि नाम्ना किमपि चेत् सः अधमकाव्यः। कुन्तकः वक्रोक्ति संप्रदायस्य प्रवर्तकः भवति। सः वक्रोक्ति जीवितम् इति ग्रन्थं विरचित। तत्र वक्रोक्ति नाम सः कुन्तकः वदति यदि शोभाजनकेषु तत्त्वेषु वयं पश्यामः चेत् वक्रोक्ति एव सर्वम् अस्ति। पुनः औचित्य संप्रदाये क्षेमेन्द्रः औचित्य विचार चर्चा इति ग्रन्थं लिखितवान् अस्ति। सः किं वदति? यदि शोभाजनकेषु तत्त्वेषु औचित्यं नास्ति चेत् काव्यस्य शोभा न वर्धयितुं शक्यते। तर्हि कथनस्य अभिप्रायः इदमेव अस्ति, यथा शाकम् अस्माभिः निर्माणं क्रियते शाकस्य, यदि तत्र लवणं नास्ति चेत् तत् किमुच्यते? सम्यक् न रोचते। नाम विना लवणेन तु अस्माकं भोजनमेव न भवति। तत्र हरिद्रा वा मिर्चिका वा न्यूना भवति चेत् चलति। तथैव कस्यापि मते हरिद्रिका न स्यात् चेत् चिन्ता नास्ति, कस्यापि मते लवणं नास्ति चेत् चिन्ता नास्ति। तदवदेव अनेके आचार्याः सन्ति। तेषाम् आचार्याणां मुण्डे मुण्डे मतभिन्ना वर्तते। नाम कोऽपि कश्चन आचार्यः रसं प्रधानम् अनुमिनोति, कश्चन अलङ्कारं, कश्चन रीतिं, कश्चन ध्वनिं, वक्रोक्तिं, अनन्तरम् औचित्यं। तथैव अस्माकं एतत् तु शास्त्रीय विचार चर्चा जाता, शास्त्रीय संप्रदायानां चर्चा जाता। तथैव अस्माकं धार्मिक संप्रदायाः भवन्ति। षट् संप्रदायेन अस्माकं शास्त्रस्य रक्षा भवति। तत्र रसः वा प्रधानः भवतु, रीति वा प्रधाना स्यात्, ध्वनि वा प्रधाना स्यात्,
अलङ्कारः इत्यादयः। विना एतेषु षट्सु तत्त्वेषु यदि कश्चन न भवति चेत् सः काव्यः सम्यक् न रोचते। परञ्च ते आचार्याः स्वकीयं मतं प्रधानम् इति वदन्ति। नाम अलङ्कार विना काव्यं काव्यमेव नास्ति, अलङ्कारः सर्वान् तत्त्वान् परिपोषयति इति वदन्ति। तेषां तद् मतमस्ति, तद् भिन्नं वर्तते। अनन्तरं धार्मिकसम्प्रदायाः भवन्ति, वैष्णवसम्प्रदायः, शैवसम्प्रदायः, रामानुज इत्यादयः। यथा अस्माकं शास्त्रीयसम्प्रदायाः ये आचार्याः सन्ति तेषां कर्तव्यं किमस्ति? शास्त्रस्य रक्षा। तथैव अस्माकं ये धार्मिकसम्प्रदायकाः आचार्याः सन्ति तत्रापि तेषाम् एकमेव कर्तव्यम् अस्ति, धर्मस्य रक्षणम् इति। तत्र किमस्ति? हिन्द्यां किञ्चित् वदामि। धार्मिक संप्रदायों में और शास्त्रीय संप्रदायों में जिस प्रकार संप्रदाय धार्मिक संप्रदायों में धर्म की रक्षा की जाती है, उसी प्रकार शास्त्रीय संप्रदाय नाम जो भरतनाट्य, भरतमुनि, उसके बाद जो क्षेमेंद्र, कुंतक इत्यादि जो हुए हैं षट संप्रदाय, 6 आचार्य, उन सब के क्या हैं? अलग अलग मत हैं। तो वो बोलते हैं कि हमारा जो मत है उसी के कारण ही हम ये संस्कृत साहित्य, संस्कृत काव्य शोभाजनक हो रहा है। लेकिन वो सब तत्वों के कारण ही होता है। और दोनों ही संप्रदायों का, धार्मिक संप्रदाय और आचार्य संप्रदाय, शास्त्रीय संप्रदाय, दोनों का ही कर्तव्य है कि वो धर्म की रक्षा करते हैं और ये शास्त्रों की रक्षा करते हैं। धर्म की रक्षा जब होगी जब हम शास्त्रों के पढ़ेंगे, और शास्त्रों को जब हम पढ़ेंगे कब? जब हम खुद धर्म के मार्ग पर चल रहे होंगे। तो धर्म की रक्षा करने में शास्त्रीय संप्रदाय या शास्त्रीय जो साहित्य है वो हमें सहायता करता है, और साहित्य के लिए हमें धार्मिक भी जरूरी बनना होता है। तो इतना कह करके मैं जैसा अपनी यथामतिम प्रतिपाद्य शास्त्रीय संप्रदाय अनन्तरं धार्मिक संप्रदायोः तुलनात्मकं किञ्चित् विवरणं दत्तवान्। इतोपि यदि भवति चेत् आगामी काले पुनः वदामि। जयतु संस्कृतं, जयतु भारतम्।